गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। हरिः ॐ। अग्निमीळे पुरोहितं यज्ञस्य देवमृत्विजं होतारं रत्नधातमम् अग्निः पूर्वेभिर्षिभिरीड्यो नूतनैरुतां सदेवां एह वक्षति अग्निनारयमश्नवत्पोषमेव दिवे दिवे यशसं वीरवत्तमम् अग्नेयं यज्ञमध्वरं विश्वतः परिभूरसि स इद्देवेषु गच्छति अग्निर्होता कविक्रतुः सत्यश्चित्रश्रवस्तमः देवो देवेभिरागमत यदङ्गदाशुषे त्वमग्ने भद्रं करिष्यसि तवेत्तत्सत्यमङ्गिरः उपत्वाग्ने दिवे दिवे दोषावस्तरधिया वयं नमो भरन्त एमासि राजन्तमध्वराणां गोपामृतस्य दीदिवीं वर्धमानं स्वेदमे स नः पितेव सूनवेग्ने सूपायनो भवाम् स च स्वानस्वस्तये वायवाया हि दर्शते मे सोमा अरङ्कृताः तेषां बाहिश्रुधी हवं वाय उक्थेभिर्जरन्ते त्वामच्छाचरिताराः सुतसोमा अहर्विदाः वायो तव प्रपृञ्चति धेनादिकातिदाशुषे उरुची सोमापीतये इन्द्रवायू इमे सुता उपप्रयोभिरागतम् इन्दवो वामुषन्तिः वायविन्द्रश्च चेतथः सुतानां वाजिनीवसु तावाजातमुपद्रवत वायविन्द्रश्च सुनुवत आयातमुपनिष्कृतम् मक्ष्वीत्थाधियानरा मित्रं हूवे पूतदक्षं वरुणञ्जरिषादसं धियं घृताचीयं साधन्ता ऋतेन मित्रावरुणावृतावृधावृतस्पृशा क्रतुं बृहन्तमाशाथे कवीनो मित्रावरुणात् विजाता उरुक्षया दक्षं दधाते अपसम् अश्विनाय युवरीरिषो द्रवत्पाणिशुभस्पती पुरुभुजा च नस्यतम् अश्विना पुरूदंससा नराशवीरया धिष्ण्यावनातङ्गिराः दस्रायुवाकवस्तुदाना सत्यावृक्तबर्हिषः आयातमृदरवर्तनी इन्द्राया हि चित्रभानो सुता इमे त्वायवाः अण्वीभिस्तना पूतासाः इन्द्राया हि धियेषितो विप्रजूतः सुतावतः उपब्रह्माणि वाहताः इन्द्राया हि तूजानोपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः ओमासश्चर्षणीधृतो विश्वे देवास आगता दाश्वांसो दाशुषः विश्वे देवासोऽप्तुरः उस्रा इव स्वसराणि विश्वे देवासो असृध एहि मायासो अद्रुहाः मेधन्युषन्तबह्नयः पावकानः सरस्वती वाजेभिर्वाजनीवती यज्ञं वष्टुधिया वसुः चोदयित्री सुनृतानाञ्चेतन्ती सुमतीनाम् यज्ञन्दधे सरस्वती महोर्णः सरस्वती प्रचेतयति केतुना धियो विश्वाविराजति सुरूपकृत्नुमूतये सुदुघामिव गोदुहे जुहूमसिद्य विद्यवि उपनः सवनागहि सोमस्य सोमपाः पिबा गोदायिद्रेवतो मदाः अथा ते अन्तमानां विद्यामसुमतीनां मानो अतिख्यागहि परेहि विक्रमस्त्रोतमिन्द्रं पृच्छाविपश्चितं यस्ते सखिभ्य आवरम् उत ब्रुवन्तु नो निदो निरन्यतश्चिदारदा दधाना इन्द्र इद्दुवाः उत नः सुभगां वरिरवोचेयुरदस्मकृष्टयाः स्यामेदिन्द्रस्य शर्माणि एमाशुमाशवे भरयज्ञश्रियान्नृमादनं पतयन्मन्दयत्सखम् अस्य पीत्वा शतक्रतोघनो वृत्राणामभवः प्रावो वाजेषु वाजनं तन्त्वा वाजेषु वाजनं वाजयामश्शतक्रतो धनानामिन्द्रसातये यो रायो वनिरं महान्त्सुपारस्वन्वदः सखा तस्मा इन्द्राय गायता आत्वेतानुषीदतेन्द्रमभिप्रगायता सखायस्तोमवाहसः। पुरुतमं पुरूणामीशानं वार्याणाम् इन्द्रं सोमे स चासुते सखा नो योग आभूवत्सराये स पुरन्ध्याम् गमद्वाजेभिरासनाः यस्य संस्थेन वृणवते हरी समत्सुशत्रवः तस्मा इन्द्राय गायता सुतपावने सुता इमेषु च योऽयन्ति वीतये सोमासो दध्याशिरः त्वं सुतस्य पीतये सद्यो वृद्धो जायथाः इन्द्रज्यैष्ठ्याय सुक्रतो आत्वा विशन्त्वा शवः सोमास इन्द्रगिर्वणः शन्ते सन्तु प्रचेतसे त्वां स्तोमा वीवृधन्त्वा मुक्थाशोतक्रतो त्वां वरधन्तु नो गिराः अक्षीतोतिस्सनेदिमं वाजमिन्द्रः सहस्रिणम् यस्मिन् विश्वानि पुंस्या मानो मरताभिद्रुहन्तनूनामिन्द्रगिर्वणः ईशानो यवयावधम् युञ्जन्ति ब्रध्नमारुषञ्चरान्तम् परीतस्थुषाः रोचन्ते रोचनादिवि युञ्जन्त्यस्य काम्या हरिविपक्षसारथे शोणाधृष्णूर्वाहोसा केतुं कृणवन्न केतवे पेशो मर्या अपेशसे समुषद्भिरजायथाः आदहस्वधामनुपुनरगर्भत्वमेरिरे दधानानाम यज्ञम् वीरुचिदारुजत्नुभिर्गुहाचिदिन्द्रवह्निभिः अविन्दौ श्रिया अनु देवजन्तो यथा मतिमच्छा विददवसुङ्गिराः महामानुषतश्रुतम् इन्द्रेण संहिदृक्षसे संजगमानो विभ्युषा मन्दूसमानवरचसा अनवद्यैरभिद्योभिर्मुखः सहस्वदर्चति गणैरिन्द्रस्य काम्यैः अतः परिजमन्नागहि दिवो वा रोचनादधि समस्मिन् गिराः इतो वा सातिमीमहे दिवो वा पार्थिवादधि इन्द्रं महो वा रजसः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणाः इन्द्रं वाणीरनूषता इन्द्र इद्धर्योः स च सम्मिश्ल आवचो युजा इन्द्रो वज्री हिरण्ययाः इन्द्रो दीर्घाय चक्षस आसूर्यं रोहयद्दिवि विगोभिरद्रिमयिरयत इन्द्रवाजेषु नो वसहस्रप्रधनेषु च उग्रौग्राभिरुतिभिः इन्द्रं वयं मोहाधन इन्द्रमर्भे हवामहे युजं वृत्रेषु वज्रिणं स नो वृषन्नमुञ्चरुं सत्रादावन्नपावृधि अस्मभ्यमप्रोतिष्कुतः तुञ्जे तुञ्जेय उत्तोरये स्तोमा इन्द्रस्य वज्रिणाः न विन्धे अस्य सुष्टुतिम् वृषायूथे वंसावः कृष्टीरीयर्योजोसा ईशानो अप्रोतिष्कुतः य एकश्चर्षणीनां वसूनामिरज्यति इन्द्रः पञ्चक्षितीनाम् इन्द्रं वो विश्वतस्पर्यहवामहे जनेभ्यः अस्माकमस्तु केवलः एन्द्रसानसिंरयं सजित्वानं सदासहं वर्षिष्ठमूतये भरा नियेन मुष्टिहत्यया निवृत्रारुणधामहै त्वोतासोऽन्यर्वता इन्द्रत्वोतास आवयं वज्रङ्घनादीमहि जयेम संयुधिस्पृधाः वयं शूरेभिरस्त्रोभिरिन्द्रत्वया युजा वयं सासह्यामावृतन्यतः महो इन्द्रः परश्चनु माहित्वमस्तु वज्रिणे जौर्न प्रथिनाशवाः समूहे वाय आशतनरस्तोकस्य सनीतौ विप्रासो वाध्यायवाः यः कुक्षिः सोमपातोमः समुद्र इव पिनवोते उर्वीरापो न काकुदाः एवाह्यस्य सूनृता विरप्षी गोमतीमही पक्वा शाखा न दाशुषे एवाहिते विभूतय ऊतय इन्द्रमावते सद्यश्चित्सन्दिदाशुषे एवाह्यस्य काम्यास्तोम उक्थं च शंस्या इन्द्राय सोमपीतये इन्द्र हिमत्स्यन्धसो विश्वेभिः सोमपर्वभिः महामभिष्टिरोजसा हेमेनं सृजता सुते मन्दिमिन्द्राय मन्दिने चक्रिं विश्वानि चक्रये मत्स्वासु क्षिप्रमन्दिभिस्तोमेभिर्विश्वचर्षणे स चैषु सवनेष्वा असृगरमिन्द्र ते गिरः प्रतित्वामुदोहा सदा अजोषा वृषभं पतिं सञ्चोदय चित्रमर्वाग्राधो इन्द्रवरेण्यम् असदित्ते विभुप्रभु अस्मान्सु तत्र चोदयेन्द्रो रायैर्भस्वतः। त्वविद्युम्न यशस्वतः सङ्गोमोदिन्द्रवादवदस्मे पृथुश्रवो बृहद विश्वायुरधेह्यक्षीदम् अस्मे धेश्रवो बृहद्युम्नं सहस्रसातोमम् इन्द्रतारथिनीर्षाः वसोरिन्द्रं वसुपतिङ्गीर्भिर्गृणन्त अरुग्मियम् होमगन्तारमूतये सुते सूतेऽन्योकसे बृहद्बृहत एदर्हि इन्द्राय शूषमर्चति गायन्ति त्वा गायत्रिणोर्चञ्चर्कमर्किणाः ब्रह्माणस्त्वा शतक्रत उद्वंशमीव येमिरे यत्सानोस्सानुमारोहद्भूर्यस्पष्टकरत्वम् तदिन्द्रो अर्थञ्चेतति यूथेन वृष्णिरेजति योक्ष्वाहि केशिना हरिवृषणाकक्ष्यप्रा अथ न इन्द्र सोमपागिरामुपश्रुतिञ्चराम् एहि स्तोमामभिस्वराभिगृणीशारुवा ब्रह्म च नो वसो सचेन्द्र यज्ञं च वरधया उक्थमिन्द्राय शंस्यं रथनम्बुरनिषिधे शक्रो यथा सुतेषु नोरारणत्सख्येषु च तमित्सखित्वयी महेतं रायेतं सुवीर्ये सशकर उतनश्शकदिन्द्रो वसुदयमानः सुविवृतं सुनिरजमिन्द्रत्वादातमिद्यशाः गवामपौरजं रोधिकृणश्वराधो द्रिवः न हित्वा रोदसी उभेरोघायमाणमिनवतः जेषस्वरौवतीरपस्सङ्गा अस्मभ्यन्धूनुहि आश्रुत्कर्णश्रुधी हवन्नूचिद्दधिष्व मे गिराः इन्द्रस्तोममिमं मम कृष्वायुजश्चिदन्तरम् विद्माहित्वा वृषन्दमं वाजेषु हवनश्रुतं वृषन्दमस्य हूमह ऊतिं सहस्रसातो माम् आतून इन्द्रकौशिकमन्दसानस्तुतं पीबा नव्यमायुः प्रसूतिरकृधी सहस्रसामृषिं परित्वा गिरवणो गिर इमा भवन्तु विश्वताः वृद्धायुमनुवृद्धो यो जुष्टा भवन्तु जुष्टयः इन्द्रं विश्वावीवृधान्समद्रव्य च संगिराः रथीतमं रथीनां वाजानां सत्पतिं पतिं सख्येत इन्द्रवाजिनो मा भेम शवसस्पते त्वामभिप्रणो नमो जेतारम पराजितं पूर्वीरिन्द्रस्य रातयो न विदस्यन्त्यूतयाः यदि वारस्य गोमातस्तोतृभ्यो मंहते मघं पुरां हिन्दुर्युवा कविरमितौजा अजायता इन्द्रो विश्वस्य कर्मणो धरता वज्री पूरुष्टुतः त्वं वलस्य गोमतोपावरद्रिवो बिलं त्वां देवा अबिभृशस्तुज्यमाना सा विषुः तवाहं शूररातिभिः प्रत्यायं सिन्धुमावदन्न उपातिष्ठन्त गिरवणो विदुष्टे तस्य कारवाः मायाभिरिन्द्रमायिनं त्वं शुष्णमवातिरः विदुष्टे तस्य मे धीरास्तेषां श्रवांस्युत्तीरा इन्द्रमीशानमोजसाभिस्तोमानूषता सहस्रं यस्य रातय उत वासन्ति भूयसीः अग्निन्दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् अग्निमग्निं हवीमभिः सदा हवन्दविष्पतिं हव्यवाहं पुरुप्रियम् अग्ने देवां इह वहजज्ञानवृक्तबर्हिषे असि होता न ईड्याः ताम् ऊषतो विबोधय यदग्ने यासीदूत्यम् देवैरासत्सि बर्हिषि घृता हवनदीदिवः प्रतिष्मरिषतोदहाम् अग्ने त्वं रक्षस्विनाः अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवार्यौहास्यः कविमग्निमुपस्तु तत्यधरं माणमध्वरे देवमामीव चातोनं यस्त्वामग्ने हविष्पतिर्दूतं देव सपर्यति तस्य स्म प्रापिता भवा यो अग्निन्देववीतये हविष्मामाविवासति तस्मै पावकमृळया स नः पावकदीदिवोऽग्ने देवां इहावह उपोयज्ञं हविश्च नः स नस्तवानाभोरगायत्रेण नवीयसा रयिं वीरवतीमिषम् अग्ने शुक्रेण शोचिषा विश्वाभिर्देवहूतिभिः इमं स्तोमञ्जुषस्वनः सुसमिद्धो न आवह देवां अग्ने हविष्मते होतः पावकयक्षी च मधुमन्दन्तनूनपाद्यज्ञं देवेषु नः कवे अद्याकृणुहि वीतये नराशंसमिह प्रियमस्मिन् यज्ञ उपौह्वये मधुदेवं हविष्कृतम् अग्ने सुखत मे रथे देवां ईडितावहाम्। असि होतामनुर्हितः स्तृणीदबर्हिरानुषघृतपृष्ठं मनीषिणः यत्रामृतस्य चक्षोणं विश्रोयन्तामृतावृधोद्वारो देवीरसश्चताः अद्यानूनं च यष्टवे नक्तोषासा सुपेशसास्मिन् यज्ञ उपौह्वये इदन्नो बर्हिरासदे तासु जुह्वा उपौह्वये होतारादैव्या कवी यज्ञन्नो यक्षतामिमम् इडा सरस्वती मही तिस्रो देवीर्मयो भुवाः बर्हिस्सीदन्त्वसृधाः इह त्वष्टारमग्र्यं विश्वरूपमुपौह्ये अस्माकमस्तु केवलः अवसृजा वनस्पते देवो देवेभ्यो हविः प्रदातुरस्तु चेतोनम् स्वाहा यज्ञं कृणोतनेन्द्राय यज्वनो गृहे तत्र देवामुपौह्ये अयभिरग्ने दुवो गिरो विश्वेभिः सोमोऽपीतये देवेभिर्याहि यक्षी च आत्वा कणवा अहूषत गृह्णन्ति विप्रते धियाः देवेभिरग्न आगहि इन्द्रवायू बृहस्पतिं मित्राग्निं भूषणं भगम् आदित्यान्मारुतङ्गणं प्रवो भ्रियन्त इन्दवो मत्स्रामादयिष्णवाः द्रप्सामध्वश्च मूषदाः ईळते त्वामावस्यवः कणवासो वृक्तबर्हिषः हविष्मन्तो अरङ्कृताः घृतपृष्ठा मनोयुजो ये त्वा वहन्ति वह्नयः आदेवान्त्सोमापीतये तानि यजत्रां व्रतावृथोऽग्ने पत्नीव तस्कृधि मध्वस्तु जुह्वपायया ये यत्राय ईड्यास्ते ते पिबन्तु जुह्वया मधोरग्नेव षट्कृति आकीं सूर्यस्य रोचनाद्विश्वान् देवां उषर्वुधाः विप्रो होते हवक्षति विश्वेभिः सोम्यं मध्वग्न इन्द्रेण वाजुना पिबामित्रस्य धामाभिः त्वं होतामनुर्हितोऽग्ने यज्ञेषु सीदसि सेमन्नो अध्वरं योक्ष्वा ह्यरुषि रथे हरितो देवरोहिताः ताभिर्देवां इहावह इन्द्रसोमं बिव अरुतना त्वा विशन्विन्दवः मत्सरासस्तदोकसः मरुतः पिबत अरुतना पोत्राद्यज्ञं पूनीतना यूयं हेष्ठासु दानवः अभियज्ञं गृणीहिनोऽग्नावो नेष्टः पिब अऋतुना त्वं हिरत्नधासि अग्ने दयां इहावह सादया योनिषु त्रिषु परिभूष पिब अऋतुना ब्राह्मणादिन्द्रराधसः पिबा सोममृतुं वरनु तवेद्धि सख्यमस्त्रोदं युवं दक्षन् धृतव्रतमित्रावरुणदूळभं ऋतुना यज्ञमाशाथे द्रविणोदाद्रवीणसोऽग्रावहस्तासु अध्वरे यज्ञेषु देवमीळते द्रविणोदाददातु नो वसूनि यानि शृण्विरे देवेषु दावनामहे द्रविणोदाः पीपीषति जुहोत प्रचतिष्ठता नेष्ट्रातृतुभिरिष्यता यत्तवातुरीयमृतुभिर्द्रविणोदो यजामहे अधस्मानो ददिर्भवा अश्वीना पिबतं मधुदीद्यग्नी शुचिव्रता ऋतुना यज्ञवाहसा गार्होपत्तेन सन्त्य ऋतुना यज्ञनीरसि देवान् देवयते योरा आत्वा वहन्तु हरायो वृषाणं सोमपीतये इन्द्रतवासूररक्षसः इमाधानाघृतस्नुवो हरी इहोपवक्षतः इन्द्रं सुखतमे रथे इन्द्रं प्रातर्हवामह इन्द्रं प्रयत्यध्वरे इन्द्रं सोमस्य पीतये उपनस्तुतमागहि हरिभिरिन्द्रकेशिभिः सुते हित्वा हवामहे सेमन्नस्तोममागैषुपेदं सवनं सुतम् गौरो न तृषितः पीबा इमे सोमास इन्दवस्सुतासो अधिबर्हिषि तामिन्द्रसहसे पिबा अयन्ते स्तोमोऽग्र्योर्हृदि स्पृगस्तु शन्तमः अथ सोमं सुतं पीबा विश्वमित्सवनं सुतमिन्द्रो मदाय गच्छति वृत्रः सोमपीतये सेमन्नः काममावृणगोभिरश्वैश्शतक्रतो स्तवामत्वा स्वाध्याः इन्द्रावरुणयोरहं सम्राजोरव आवृणे तानो मृळातैदृशे गन्ताराहिस्थो वसे हवं विप्रस्य मावतः धर्ताराचर्षणीनाम् अनुकामन्तर्पयेथामिन्द्रावरुणराय आ तावान्नेतिष्ठमीमहे युवाकुहि शचीनां युवाकुसुमतीनां भूयाम वाजदावनाम् इन्द्रः सहस्रदावनां वरुणशंस्यानां क्रतुर्भवत्योक्थ्याः तयोरिदवसा वयं सनेमनि च धीमहि स्यादुत प्ररेचोनम्। इन्द्रावरुणेन्द्राग्नी। मित्रावरुणवामहं हुवे चित्राय राधसे अस्मान् सुजिग्युषस्कृतम् इन्द्रावरुणनूनुवां शिषासन्तीषु अस्मभ्यं शर्म यच्छतम् प्रवामश्नोतु सुष्टुतिरिन्द्रावरुणयां हुवे यामृधाथे सधस्तूतिं सोमानं स्वराणं गृह्णि ब्रह्मणस्पते कक्षीवन्तं यौषिजः यो रेवान् यो अमीवः वसुवित्पुष्टिवर्धनः सनस्य शक्तुयस्तुरः मानश्यंसो अररुषो धूर्तिः प्रणङ्मर्त्यस्य रक्षाणो ब्रह्मणस्पते सखा वीरो नरिष्यति यमिन्द्रो ब्रह्मणस्पतिः सोमो हिनोतिमर्त्यं त्वन्तं ब्रह्मणस्पते सोम इन्द्रश्च मर्त्यं दक्षिणापात्वं हसः सदोसस्पतिमद्भूतं प्रियमिन्द्रस्य काम्यं सनिम्मेधामयाशिषं यस्मादृतेन सिद्ध्यति यज्ञो विपश्चितश्चन सधीरां योगो मिनवति आदृध्नोति हविष्कृतिं प्राञ्चं गृणोत्यध्वरं होत्रा देवेषु गच्छति नराशंसं सुधृष्टमपश्यं सप्रथस्तमं दिवो न सदममखसं प्रतित्यञ्चारुमध्वरङ्गोपीठाय प्रहूयसे मरुद्भिरग्न आगहि न हि देवो न मर्त्यो महस्तव क्रतुं परः मरुद्भिरग्न आगहि ये महोरजसो विदुर्विश्वे देवासो अद्रुहाः मरुद्भिरग्न आगहि य उग्रारकमानृचुरनाधृष्टास ओजसा मरुद्भिरग्न आगहि ये शुभ्राघोरवर्पसः सुक्षत्रासोरिषादसः मरुद्भिरग्न आगहि ये नाकस्याधीरोचने दिवि देवास आसते मरुद्भिरग्न आगहि ये ईङ्खयन्ति पर्वतान्तिरः मरुद्भिरग्न आगहि आये तन्वन्ति रश्मिभिस्तिरः मरुद्भिरग्न आगहि अभित्वा पूर्वपीतये सृजामि सोम्यं मधु मरुद्भिरग्न आगहि। प्रथमाध्यायः समाप्तः।